नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या हरिषु शिवतमा शिवं बभूवते तनुः शिवाशरभ्यायातवदयानो रुद्रमृडया या ते रुद्रशिवा तनूर्घोरा पापकाशिनी दयानस्तनुभाषन्तमया गिरिशन्ता विचाकशे या विशुं गिरिशन्तहस्ते विमर्शस्तवे शिवां गिरित्रतां कुर्वाहि पुंसीं पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मपुंसुमना असत् अध्यवोचद विभक्ता प्रथमो दैत्योऽभिषक् अहेकश्च सर्वाहाज्यं वयः सर्वाहाश्च यातु धान्यः असौ यस्ताम्रोमर्दमुदभप्रस्सु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षश्रिता सहस्रशो वैशाखुम्नेन हीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपाहदिशन्नदुषन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अधो ये अस्य सत्त्वादोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुपयोराग्नियोर्जां याश्च ते हस्तरिषवः पराता भगवो वप अवदत्यतनुस्त्वगुं सहस्राक्षशतेषु ते निषेव्य शल्याणामुखा शिवो नः सुमना भव विद्यं तनुग्रमन्त्रिणो विशल्यो माणवातुं पुता अनेशन्नस्येषव आपुरस्य रिषं गतिः या ते हेतिर्मे दुष्टमास्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिदेवन्वनो हेतिरस्मान् पृणक्तु विश्वतः अथो यैषुतिस्तवाने अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये निशान्तपतये नमो नमो वृक्षेभ्यो परिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पतीनां पतये नमो नमो बभ्रुषाय विभ्यालिनेतानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ददामिने क्षेत्राणां पतये नमो नमः सूताय अन्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्मृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय दिव्यादिनः व्याधिनीनां पतये नमो नमः प्रकुपाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण निषुतिमते तस्कराणां पतये नमो नमो पञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमः सृडाविभ्यो जिगागुं सद्यो उष्णतां पतये नमो नमो शिवभ्यो रक्तं चरन्त्यं प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय पुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः धन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जात्यभ्यश्च वो नमो नमस्तिष्ठद्भ्यो तावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नाभ्यायेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो माभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वभृभ्यश्च वो नमो नमो मृगयुभ्यश्वरेभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रपद्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीनुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च
शवाय च नमः आशवे चाचिराय च नमः शीघ्रियाय च शीघ्राय च नमः पूर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोऽप्याय च प्रतिसर्याय च नमो ज्ञाम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्रोत्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः शवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो कृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः ताड्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः गोप्याय च वट्याय च नमो वश्याय च वश्याय च नमो वेद्याय च विद्युत्याय च नमः ईन्द्रियाय च नव्याय च नमो वाद्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः स्थाम्नाय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तेत्याय च कोल्याय च नमः पार्याय च मार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाद्याय च नमः हिरण्याय च प्रपद्याय च नमः किपुंशिलाय च क्षयनाय च नमः कपन्दिने च पुलस्तये च नमो गोष्ठ्याय च कृत्याय च नमः स्थल्प्याय च गेट्याय च नमः काट्याय च गप्परेष्ठाय च नमो प्रलयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय चोलभ्याय च नमः पूर्याय च सूर्याय च नमः वन्याय च वर्णशद्याय च नमो अगुणवाणाय च विद्रते च नमः आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वद्येभ्यो नमः निर्हतेभ्यो नमः आमीवद्येभ्यः रामे अन्नसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोपो येषां किञ्चनाममत् या ते रुद्रशिवा तनो शिवा विश्वाः वेशति शिवा रुद्रस्य वेशति दयानो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयत्रीराय प्रवरामहे पतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं गावे अस्मिन्नलादुरम् मृडालो रुद्रो तनो वयस्कृति क्षयत्रीराय तपसा विधेमते यच्छञ्चयोश्च मनुराय देविदादश्यामतवरुद्रः प्रणीतौ मानो महान्तमुदमानो अर्भकं मानवुक्षन्तमुदमानवुक्षितं मानो वदेव्युदरं मोदमादरः प्रियामानस्तनोरुद्धरीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रपामितो वदीर्भविष्मन्तो नमसा विधेमते आनन्दे गोग्नमुखपूषग्ने क्षयद्वीराय सुन्दवस्मेते अस्तु रक्षागोमदिदेवभूषदा संशर्मयतद्विपर्हाः प्रतिशतन्दः मृगन्मिमूतः भूग्रं अस्मन्युपवंसेनाः यस्य हेतुर्गुणत्वरित्वेषस्य नदिरायोः वस्तिरभगवद्यस्तनुष्वमेकस्तोकाय तनयाय वृणया नीरुष्टवशिवतशूरस्वनामव परमेरक्षाय धन्विदाय कृत्यं वसाराचरविराटं दिव्यदानये विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्भेतयोन्यवस्मन्निव बन्धुताः सहस्राणि सहस्रदा बाहुस्तव हेतयः तासामीशानो भगवत्पराचीनामुदाकृति सहस्राणि सहस्रशो ये रुद्रामधिभूम्याः तेषां सहस्रयोजने वदन्तानि तन्मसि अस्मिन् महद्यर्णवे अन्तरिक्षे भवाति
नीलग्रीवाश्रिकण्ठाः सर्वा अवहक्षमाचराः ग्रीवाश्रिकण्ठाधिपतिं रुद्रा उपश्रुताः वृक्षिस्तिञ्चरा नीलग्रीवा विलोहिताः विभूतानामधिपतयो विशितासक्तपर्दिनः ये अन्येषु विविध्यं विपात्रेषु विगतोऽध्यमान् ये पदां पतिरक्षेल्लभृतायव्युतः ये तीर्थानि प्रसरन्ति श्रुतावन्दोनि सङ्गिणः ये एतावन्दश्च भूयागुंसश्च दिशो रुद्राणितस्थिरे सहस्रयोजने पतन्तानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राशेर्दश दक्षिणा दश प्रदेशेर्दशोदिशेर्दशोद्वास्तेभ्यो नमः हृदयन्तु देयं विष्णो यस्य नोद्वेष्टितं ओझं ते ददामि सर्वकय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमावृतात् यो रुद्रो हस्तव्यो अप्सु यहोषधीषु यो रुद्रो विश्वाभुवनादिवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयुसंवादा मृत्यो मध्याय अन्तवे नायज्ञस्य मायया सर्वाणमयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो भाविशान्तकः नीनान्नीनाभ्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमुष्टु यश्विषुसुतं वायो विश्वस्य क्षयनिवेशयस्य विश्वापयेतो मनसाय रुद्रं नमो मृत्देवमधुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववे सरोजगुं शिवाभिवर्षणः ॐ शान्ति शान्ति शान्तिः भक्ता विष्णु सजोष सेवा बद्धन्तु वाङ्गिरः निर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रसिद्धिश्च मे प्रसिद्धिश्च मे वेदिश्च मे प्रदश्च मे स्वरश्च मे श्लोकश्च मे शापश्च मे श्रुतिश्च मे ज्योतिश्च मे सुमश्च मे प्राणश्च मे अपारश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महादेवं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे